अग्नजो वाजवश्चैव अग्नजो वाजवश्चैव अग्नजो वाजवश्चैव अग्नजो वाजवश्चैव अग्नजो वाजवश्चैव एतदस्य पराजडम् एतदस्य पराजडम् एतदस्य पराजडम् एतदस्य पराजडम् एतदस्य पराजडम् पृच्छामित्वा परं भृत्युं पृच्छामित्वा परं भृत्युं पृच्छामित्वा परं भृत्युं पृच्छामित्वा परं भृत्युं पृच्छामित्वा परं भृत्युम् अवमं मध्यपञ्चतुम् अवमं मध्यपञ्चतुम् अवमं मध्यपञ्चतुम् अवमं मध्यपञ्चतुम् अवमं मध्यपञ्चतुम् लोकं च पुण्यपापानां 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 एतत्पृच्छामि सम्प्रति एतत्पृच्छामि सम्प्रति एतत्पृच्छामि सम्प्रति एतत्पृच्छामि सम्प्रति एतत्पृच्छामि सम्प्रति अममाहुः परं मृत्युम् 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 पवमानन्तु मध्यमम् पवमानन्तु मध्यमम् पवमानन्तु मध्यमम् पवमानन्तु मध्यमम् पवमानन्तु मध्यमम् अग्निरेवावमो मृत्युः अग्निरेवावमो मृत्युः अग्निरेवावमो मृत्युः अग्निरेवावमो मृत्युः अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते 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 चन्द्रमाश्चतुरुच्यते